शिवानन्दलहरी ऐङ्कार ह्रीङ्कार रहस्ययुक्ता श्रीङ्कारगूढार्थ महाविभूत्या ओङ्कारमर्मप्रतिपादिनीभ्यां नमो नमः श्री गुरुपादुकाभ्यां कलाभ्यां चूडालङ्कृतशशिकलाभ्यां निजतपःफलाभ्यां भक्तेषु प्रकटितफलाभ्यां भवतु मे शिवाभ्याम् अस्तोकत्रिभुवनशिवाभ्यां हृदि पुनर्भवाभ्याम् आनन्दस्फुरदनुभवाभ्यां नतिरियं गळन्ति शम्भो त्वच्चरितसरितः किल्बिषरजः दळन्ति धीकुल्या शरणिषु पतन्ति विजयतां दिशन्ति संसारभ्रमणपरितापोपशमनं वसन्ति मच्चेतो हृदभुवि शिवानन्दलहरी त्रयीवेद्यं हृद्यं त्रिपुरहरमाद्यं त्रिनयनं जटाभारोदारं जलदुरगहारं मृगधरं महादेवं देवं मयि सदय भावं पशुपतिं चिदालम्बं साम्बं शिवमतिविडम्बं हृदि भजे सहस्रं वर्तन्ते जगति विबुधः क्षुद्रफलदा न मन्ये स्वप्ने वा तदनुशरणं तत्कृतफलं हरिब्रह्मादीनामपि निकटभाजामसुलभं चिरं याचे शम्भो शिव तव पदाम्भोजभजनं स्मृतौ शास्त्रे वैद्ये शकुनकवितागानफणितौ पुराणे मन्त्रे वा स्तुतिनट्टनहास्येष्वचतुरः कथं राज्ञां प्रीतिर्भवति मयि कोऽहं पशुपते पशुं मां सर्वज्ञा प्रथितकृपया पालय विभो घटो वा मृत्पिण्डोऽप्यणुरपि च धूमोऽग्निरचलः पटो वा तन्तुर्वा परिहरति किं घोरशमनं वृथा कण्ठक्षोभं वहसि तरसा तर्कवचसा पदाम्भोजं शम्भोर्भज परमसौख्यं रजसुधिः मनस्ते पादाब्जे निवसतु वचस्तोत्रफणितौ करौश्चाभ्यश्चायां श्रुतिरपि कथा कर्णनविधौ तव ध्याने बुद्धिर्नयनयुगलं मूर्तिविभवे परग्रन्थान् कैर्वा परमशिव जाने परमतः यथा बुद्धिसुप्तौ रजतमिति काचास्मनिमणिः जलैपैष्टे क्षीरं भवति मृगतृष्णासु सलिलं तथा देवभ्रान्त्या भजति भवदन्यं जडजनः महादेवे त्वां मनसि च न मत्वा पशुपते गभीरे कासारे विशति विजने घोरविपिने विशाले शैले च भ्रमति कुसुमार्थं जडमतिः समर्स्पैकं चेतः सरसिजमुमानाथ भवते
सुखेनावस्थातुं जन इह न जानाति किमहो नरत्वं देवत्वं नगवनमृगत्वं मसकता पशुत्वं कीटत्वं भवतु विहगत्वादिजननं सदा त्वत्पादाब्जस्मरण परमानन्दलहरी विहारासक्तं चेत् हृदयमिह किं तेन वपुषा वटुर्वा गेही वा यतिरपि जटी वा तदितरः नरो वा यः कश्चिद्भवतु भव किं तेन भवति यदीयं हृत्पद्मं यदि भवदधीनं पशुपते तदीयस्त्वं शम्भो भवसि भवभारं च वहसि गुहायां गेहे वा बहिरपि वने वा दृशिखरे जले वा वह्नौ वा वसतु वसते किं वद फलं सदा यस्यैवान्तःकरणमपि शम्भो तव पदे स्थितं चेद्योगोऽसौ स च परमयोगी स च सुखी असारे संसारे निजभजन दूरे जडधिया भ्रमन्तं मामन्धं परय कृपया पातुमुचितं मदन्यः को दीनस्तव कृपणरक्षाति निपुणः त्वदन्यः को वा मे त्रिजगति शरण्यः पशुपते प्रभुस्त्वं दीनानां खलु परमबन्धुः पशुपते प्रमुख्योऽहं तेषाम् अपि कुमुतबन्धुत्वमनयोः त्वयैव क्षन्तव्याः शिवमदपराधाश्च सकला प्रयत्नात् कर्तव्यं मदवनमियं बन्धुसरणिः उपेक्षा नो चेत् किं न हरसि भवध्यानविमुखां दुरासा भूयिष्ठां विधिलिपिमशक्तो यदि भवान् शिरस्तद्वैधात्रं नन खलु सुवृत्तं पशुपते कथं वा निर्यत्नं करनकमुखेनैव लुलितं विरिञ्चिद्दीर्घायुर्भवतु भवता तत्परशिर चतुष्कं संरक्ष्यं सकलु भुवि दैन्यं लिखितवान् विचारः को वा मां विशदकृपया पाति शिवते कटाक्षव्यापारः स्वयमपि च दीनावनपरः फलाद्वा पुण्यानां मयि करुणया वा त्वयि विभो प्रसन्नेऽपि स्वामिन् भवदमलपादाब्जयुगलं कथं पश्येयं मां स्थगयति नमः सम्भ्रमजुषां निलिम्पानां श्रेणीर्निजकनकमाणिक्यमकुटैः त्वमेको लोकानां परमफलदो दिव्यपदवीं वहन्तस्त्वन्मूलां पुनरपि भजन्ते हरिमुखाः कियद्वा दाक्षिण्यं तव शिवमदासा च कियती कदा वा मद्रक्षां वहसि करुणापूरितदृशाः दुरासा भूयिष्ठे दुरधिपगृहद्वारघटके दुरन्ते संसारे दुरितनिलये दुःखजनके मदायासं किन्न व्यपनयसि कस्योपकृतये पदेयं प्रीतिश्चे तव शिवकृतार्थाः खलु वयं सदा मोहाटव्यां
चरति युवतीनां कुचगिरौ नटत्या सा शाखा स्वटति झटिति स्वैरमभितः कपालिन् भिक्षो मे हृदयकपिमत्यन्तचपलं दृढं भक्त्या बद्ध्वा शिव भवदधीनं कुरु विभो। धृतिस्तम्भाधारां दृढगुणनिबद्धां सगमनां विचित्रां पद्माढ्यां प्रतिदिवससन्मार्गघटितां स्मरारे मच्चेतस्फुटपटकुटीं प्राप्य विसदां जयस्वामिन् शैत्या सह शिवगणैः सेवितविभो। प्रलोभाध्यैरर्थाहरणपरतन्त्रो धनिगृहे प्रवेश्योदुक्तः सन् भ्रमति बहुधा तस्करपते इमं चेतश्चोरं कथमिह सहे शङ्कर विभो तवाधीनं कृत्वा मयि निरपराधे कुरु कृपाम् करोमि त्वत्पूजां सपदि सुखदो मे भव विभो विधित्वं विष्णुत्वं दिशसि खलु तस्या फलमिति पुनश्च त्वां द्रष्टुं दिवि भुवि वहन् पक्षिमृगताम् अदृष्ट्वां तत्खेदं कथमिह सहे शङ्कर विभो। कदा वा कैलासे कनकमणिसौधे सह गणैः वसन् शम्भोरग्रे स्फुटघटितमूर्धाञ्जलिपुटः विभो साम्ब स्वामिन् परमशिव पाहीति निगदन् विधातॄणां कल्पान् क्षणमिव विनेष्यामि सुखतः स्तवै ब्रह्मादीनां जय जय वचोभिर्नियमिनां गणानां केळीभिर्मदकलमहोक्षस्य ककुदी स्थितं नीलग्रीवं त्रिनयनमुमाश्लिष्टवपुषं कदा त्वां पश्येयं करधृतमृगं खण्डपरशुं कदा वा त्वां दृष्ट्वा गिरिशततभव्यायुगलं गृहीत्वा हस्ताभ्यां शिरसि नयने वक्षसि वहन् समाश्लिष्याघ्राय स्फुटजलजगन्धान् परिमलान् अलभ्यां ब्रह्माद्यैर्मुदमनुभविष्यामि हृदये करस्ते हेमाद्रौ गिरिशनिकटस्ते धनपतौ गृहस्ते स्वर्भुज अमरसुरभिचिन्तामणिगणे शिरस्ते सीतांसौ चरणयुगलस्थेऽखिलशुभे कमर्थं दास्येऽहं भवदर्थं मम मनः सारूप्यं तव पूजने शिवमहादेवेति संकीर्तने सामीप्यं शिवभक्तिधुर्यजनता साङ्गत्यसम्भाषणे सालोक्यं च चराचरात्मकतनुध्याने भवानीपते सायुज्यं मम सिद्धमत्र भवति स्वामिन् कृतार्थोऽस्म्यहम् त्वत्पादाम्बुजमर्चयामि परमं त्वां चिन्तयाम्यन्वहं त्वामीशं शरणं व्रजामि वचसा त्वामेव याचे विभो वीक्षां मे दिश साक्षुषीं सकरुणां दिव्यैश्चिरं प्रार्थितां शम्भो लोकगुरो मदीयमनसः सौख्योपदेशं कुरु
वस्त्रोद्धूतविधौ सहस्रकरता पुष्पार्चने विष्णुता गन्धे गन्धवहात्मतान्नपचने बर्हिर्मुखाध्यक्षता पात्रे काञ्चन गर्भतास्ति मयि चेत् बालेन्दुचूडामणे शुश्रूषां करवाणि ते पशुपते स्वामिन् त्रिलोकी गुरो नालं वा परमोपकारकमिदं त्वेकं पशूनां पते पश्यन् कुक्षिगतान् चराचरगणान् बाह्यस्थितान् रक्षितुं सर्वामर्त्यपलायनौषधमति ज्वालाकरं भीकरं निक्षिप्तं गरलं गलेन गिलितं नोद्गीर्णमेवात्मया जालोग्रः सकलामरातिभयदक्षेलं कथं वा त्वया दृष्ट्वा किञ्चकरे धृतः करतले किं पक्वजम्बूफलं जिह्वायान्हितश्च सिद्धगुटिका वा कण्ठदेशे भृतः किं ते नीलमणिर्विभूषणमयं शम्भो महात्वन् वद नालं वा सकृतेव तेव भवतः सेवानतिर्वानुतिः पूजा वा स्मरणं कथाश्रवणमाप्यालोकनं मादृशां स्वामिन्नस्थिरदेवतानुसरण यासेन किं लभ्यते का वा मुक्तिरितः कुतो भवति चेत् किं प्रार्थनीयं तदा किं ब्रूमस्तव साहसं पशुपते कस्यास्ति शम्भो भवद्धैर्यं चेदृशमात्मना स्थितिरियं चान्यै कथं लभ्यते भ्रस्य देवगणं त्रसन्मुनिगणं न स्यात् प्रपञ्चं लयं पश्यन्निर्भर एक एव विहरत्यानन्दसान्द्रो भवान् योगक्षेमधुरन्धरस्य सकलश्रेयःप्रदो योगिनः दृष्ट्वा दृष्टमतोपदेशकृतिनो बाह्यान्तरव्यापिनः सर्वज्ञस्य दयाकरस्य भवतः किं वेदितव्यं मया शम्भो त्वं परमातरङ्ग इति मे चित्ते स्मराम्यन्वहम् भक्तो भक्तिगुणावृते मृतापूर्णे प्रसन्ने मनः कुम्भे साम्भ तवाङ्घ्रिपल्लवयुगं संस्थाप्य संवित्फलम् स त्वं मन्त्रमुदीरयन्निजशरीरागारशुद्धिं वहन् पुण्याहं प्रकटीकरोमि रुचिरं कल्याणमापादयन् आम्नायां बुद्धिमादरेण सुमनः सङ्घासमुद्यन्मनः मन्धानं दृढभक्तिरज्जुसहितं कृत्वा मथित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिं चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते प्राक्पुण्याचलमार्गदर्शितसुधामूर्तिः प्रसन्नः शिवः सोमः सद्गणसेवितो मृगधरः पूर्णस्तमो मोचकः चेता पुष्करलक्षितो भवति चेदानन्दपाथो निधिः प्रागल्भ्येन विजृम्भते सुमनसां वृत्तिस्तदा जायते धर्मो मे चतुरङ्घ्रिकः सुचरितः पापं विना संगतं
कामक्रोधमदादयो विगलिताः कालासुखाविष्कृताः ज्ञानानन्द्यमहौषधिः सुफलिता कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते दीयन्त्रेण वचो घटेन कविता कुल्योपकुल्याक्रमैरानीतैश्च सदा शिवस्य चरितां भोरासि दिव्यामृतैः हृत्केदारयुताश्च भक्तिकलमा साफल्यमातन्वते दुर्भिक्षान् मम सेवकस्य भगवन् विश्वेशभीतिः कुतः। पापोत्पातविमोचनाय रुचिरैश्वर्याय मृत्युञ्जया स्तोत्रध्याननतिप्रदक्षिणसपर्यालोकनाकर्णने जिह्वाचित्तशिरोङ्घ्रिहस्तनयन श्रोत्रैरहं प्रार्थितः मामाज्ञापय तन्निरूपय मुहुर्मामेव च गाम्भीर्यं परिखापदं घनधृतिप्राकारा उद्यद्गुणस्तोमश्चाप्तबलं घनेन्द्रिनचयो द्वाराणि देहे स्थितः विद्यावस्तुसमृद्धिरित्यखिल सामग्रीसमेते सदा दुर्गातिप्रियदेव मामकमनो दुर्गे निवासं कुरु मा गच्छस्त्वमितस्तदो गिरिशभो मय्येव वासं कुरु स्वामिन् आदिकिरातमामकमन कान्तारसीमान्तरे वर्तन्ते बहुशो मृगा मददुषो मात्सर्यमोहादया स्तान् हत्वा मृगया विनोदरुचिता लाभञ्च सम्प्राप्स्यसि करलग्नमृगकरीन्द्रभङ्गो घनशार्दूलविकण्डनोस्तजन्तुः गिरिशो विशदाकृतिश्चेतकुहरे पञ्चमुखोऽस्ति मे कुतोभिः छन्दस्साकिशिखान्वितैर्द्विजवरैः संसेविते शाश्वते सौख्यापादिनि खेदभेदिनि सुधासारै फलैर्दीपिते चेतः पक्षिशिखामणे त्यज वृथा सञ्चारमन्यैरलं नित्यं शङ्करपादपद्मयुगलीनीडे विहारं कुरु आकीर्णे नखराजिकान्तिविभवैरुद्यत्सुधावैभवैराधौ तेऽपि च पद्मरागललिते हंसव्रजैराश्रिते नित्यं भक्तिवधूगणैश्च रहसि स्वेच्छाविहारं कुरु स्थित्वा मानसराजहंसगिरिजा नाथाङ्घ्रिसौधान्तरे सम्भुज्यानवसन्तसङ्गिनि हृदा रामेघजीर्णच्छदा स्रस्ता भक्तिलताच्चटा विलसिता पुण्यप्रवालाश्रिता दीप्यन्ते गुणकोरका जपवचः पुष्पाणि सद्वासनाः ज्ञानानन्दसुधामरन्दलहरी संवित्फलाभ्युन्नतिः नित्यानन्दरसालयं सुरमुनिस्वान्ताम्बुजाताश्रयं स्वच्छं सद्विजसेवितं कलुषहृत्सद्वासनाविष्कृतम् सम्भुज्यानसरोवरं व्रजमनो हंसावतंसा स्थिरं किङ्क्षुद्राश्रयपाल्वनभ्रमण सञ्जाताश्रमं प्राप्स्यसि आनन्दामृतपूरिता हरपदाम्बोजालवालोद्यता स्थैर्यो वग्नमुपेत्य भक्तिलतिका शाखोपशाखान्विता
उच्चैर्मानसकायन्मानपटलीम् आक्रम्य निष्कल्मषा नित्याभीष्टफलप्रदा भवतु मे सत्कर्म संवर्धिता सन्ध्यारम्भविजृम्भितं श्रुतिशिरस्थानान्तराधिष्ठितं सप्रेम भ्रमराभिराममसकृत्सद्वासनाशोभितं भोगीन्द्राभरणं समस्तसुमना पूज्यं गुणाविष्कृतं सेवे श्रीगिरिमल्लिकार्जुनमहालिङ्गं शिवालिङ्गितम्। भृङ्गीच्छा नटनोत्कटकरिमदग्राही स्फुरन्माधवाह्लादो नादयुतो महासितवपुः पञ्चेषुणाचादृतः सत्पक्षः सुमनो वनेषु स पुनः साक्षान्मदीये मनो राजीवे भ्रमराधिपो विहरतां श्रीशैलवासी विभुः कारुण्यामृतवर्षिणं घनविपद्ग्रीष्मच्छिदाकर्मठम् विद्यासस्य फलोदयाय सुमना संसेव्यमिच्छाकृतिं नृत्यद्भक्तमयूरमद्रिनिलयं चञ्चज्जटामण्डलम् शम्भो वाञ्छति नीलकन्धर सदा त्वां मे मनश्चातकः आकाशेन सिकी समस्तफणिनां नेत्राकलापीनतानुग्राही प्रणवोपदेशनिनदैः केकीति योगीयते श्यामां शैलसमुद्भवां गणरुचिं दृष्ट्वा नटं तं मुदा वेदान्तोपवने विहाररसिकं तं नीलकण्ठं भजे सन्ध्याघर्मधिनाज्ञयो हरिकराघातप्रभूतानकध्वानो वारिदगर्जिदं दिविशदां दृष्टिश्चटाचञ्चला भक्तानां परितोषबाष्पविततिवृष्टिर्मयूरी शिवा यस्मिन्नुज्ज्वलताण्डवं विजयते तं नीलकण्ठं भजे आद्यायामित तेजसे श्रुतिपदैर्वेद्याय साध्यायते विद्यानन्दमयात्मने त्रिजगत संरक्षणोद्योगिने ज्ञेयायाखिलयोगिभिर्सुरगणैर्गेयाय मायाविने सम्यक् ताण्डवसम्भ्रमाय जटिने सेयं नतिः सम्भवे नित्याया त्रिगुणात्मने पुरजिते कात्यायनी श्रेयसे सत्यायादिकुटुम्बिने मुनिमन प्रत्यक्षचिन्मूर्तये मायासृष्टजगत्त्रयाय सकलान्मायान्तसञ्चारिणे सायं ताण्डवसम्भ्रमाय जटिने सेयं नतिः सम्भवे नित्यं स्वोदरपूरणाय सकलानुद्दिश्य वित्ताशया व्यर्थं पर्यटनं करोमि भवता सेवां न जाने विभो मज्जन्मान्तरपुण्यपाकबलतः स्वं सर्वान्तरः स्तिष्ठस्येव्यहितेन वा पशुपते ते रक्षणीयोऽस्म्यहम् एको वारिजबान्धवक्षितिनभो व्याप्तं तमो मण्डलं भित्त्वा लोचनगोचरोऽपि भवति त्वं कोटिसूर्यप्रभः वेद्यं किं न भवस्यहो घनतरं कीदृग्भवेन्मत्तमः तत्सर्वं व्यपनीय मे पशुपते साक्षान् प्रसन्नो भव हंसः पद्मवनं समिच्छति यथा नीलाम्बुदं चातकः कोकः कोकनदप्रियं प्रतिदिनं चन्द्रं चकोरस्तथा चेतो वाञ्छति मामकं पशुपते चिन्मार्गमृग्यं विभो
गौरीनाथ भवत्पदाब्जयुगलं कैवल्यसौख्यप्रदम् रोतस्थोयहृतस्रमेण पथिकश्चायान्तरो वृष्टितः भीतस्वस्थगृहं गृहस्थनमतिभिर्दीनं प्रभुं धार्मिकम् दीपं संतमसाकुलश्च सिकिनं सीतावृतस्त्वं तथा चेतः सर्वभयापहं व्रजसुखं शम्भो पदाम्भोरुहम् अङ्कोलं निजबीजसन्ततिरयस्कान्तोपलं सूचिका साध्वी नैजविभुं लताक्षितिरुहं सिन्धुः सरिद्वल्लभं प्राप्नोतीह यथा तथा पशुपते पादारविन्दद्वयं चेतो वृत्तिरुपेत्य तिष्ठति सदा सा भक्तिरित्युच्यते आनन्दांश्रुभिरातनोति पुलकं नैर्मल्यतश्चादनं वाचा शङ्खमुखे स्थितै च जठरा पूर्तिं चरित्रामृतैः रुद्राक्षैर्भसितेन देववपुषो रक्षां भवद्भावना पर्यङ्के विनिवेश्य भक्तिजननी भक्तार्भकं रक्षति मार्गावर्तितपादुका पशुपतेरङ्गस्य कूर्चायते गण्डूषाम्बुनिषेचनं पुररिभोर्दिव्याभिषेकायते किञ्चिद्भक्षितमांसशेषकबलं नव्योपहारायते भक्तिं किं न करत्यहो वनचरो भक्तावतंसायते वक्षस्ताडनमन्तकस्य कठिनापस्मारसम्मर्दनं भृद्भृत्पर्यटनं समस्सुरशिरः कोटीरसङ्घर्षणं कर्मेदं मृदुलस्य तावकपदद्वन्द्वस्य गौरीपते मच्चेतो मणिपादुका विहरणं शम्भो सदाङ्गीकुरु वक्षस्ताडनशङ्कया विचलितो वैवस्वतो निर्जराः कोटिरोज्ज्वलरत्नदीपकलिका नीराजनं कुर्वते दृष्ट्वा मुक्तिवधूस्तनोति निभृता श्लेषं भवानीपते यच्चेतस्तव पादपद्मभजनं तस्येह किं दुर्लभम् क्रीडार्थं सृजसि प्रपञ्चमखिलं क्रीडामृगास्ते जनाः यत्कर्माचरितं मया च भवतः प्रीत्यै भवत्येव तत् शम्भो स्वस्य कुतूहलस्य करणं मच्चेष्टितं निश्चितम् तस्मान्मामकरक्षणं पशुपते कर्तव्यमेव त्वया बहुविधपरितोषभाष्पपूरस्फुटपुलकाङ्कितचारुभोगभूमिं चिरपदफलकाङ्क्षि सेव्यमानां परमसदाशिवभावनां प्रपद्ये अमितमुदमृतं मुहुर्दुहन्तीं विमलभवत्पदगोष्ठमावसन्तीं सदय पशुपते सुपुण्यपाकां मम परिपालय भक्तिधेनुमेकां जडता पशुता कलङ्किता कुटिलचरत्वं च नास्ति मयि देवा अस्ति यदि राजमौळे भवदाभरणस्य नास्मि किं पात्रम् अर्हसि रहसि स्वतन्त्रबुद्ध्या वरिवसितुं सुलभः प्रसन्नमूर्तिः अगणितफलदायकः प्रभुर्मे
जलदधिको हृदि राजशेखरोऽस्ति। आरूढभक्तिगुणकुञ्चितभावचापयुक्तैः शिवस्मरण बाणगणैरमोघैः निर्जित्य किल्बिषरिपून् विजयी सुधीन्द्रसानन्दमावहति सुस्थिरराज्यलक्ष्मीं ध्यानाजलेन समवेशतमप्रदेशम् भित्वा महाबलिभिरीश्वरनाममन्त्रैः दिव्याश्रितं भुजगभूषणमुद्वहन्ति ये पादपद्ममिह ते शिव ते कृतार्था भूदारतमुदवहद्यदपेक्षया श्रीभूदार एव किमतः सुमते लभस्वा केदारमाकलितमुक्तिमहौषधीनां पादारविन्दभजनं परमेश्वरस्य आशापाशक्लेशदुर्वासनादि भेदोद्युक्तैर्दिव्यगन्धैरमन्दैः आशासाटिकस्य पादारविन्दं चेतपेटीं वासितां मे तनोतु कल्याणिनं सरसचित्रगतिं सवेगं सर्वेङ्गितज्ञमनघं ध्रुवलक्षणाढ्यं चेतस्तुरङ्गमधिरुह्य चरस्मरारे नेतः समस्तजगतां वृषभाधिरूढा भक्तिर्महेशपदपुष्करमावसन्ति कादम्बिनीव कुरुते परितोषवर्षम् सम्पूरितो भवति यस्य मनस्तटाकस्तज्जन्म सस्यमखिलं सफलं च नान्यत् बुद्धिस्थिरा भवितुमीश्वरपादपद्मशक्ता वधुर्विरहणीव सदा स्मरन्ती सद्भावना स्मरणदर्शनकीर्तनादि सम्मोहितैव शिवमन्त्रजपेन विन्ते सदुपचारविधिष्वनुबोधितां सविनयां सुहृदं समुपाश्रितां मम समुद्धरबुद्धिमिमां प्रभो वरगुणेन नवोढवधूमिव नित्यं योगिमनः सरोजदलसञ्चारक्षमस्त्वक्रमः शम्भो तेन कथं कठोरयमराड्वक्षः कवाटक्षतिः अत्यन्तं मृदुलं त्वदङ्घ्रियुगलं हा मे मनश्चिन्तयत्येतल्लोचनगोचरं कुरु विभो हस्तेन संवाहये येष्यत्येष जनिं मनोस्य कठिनं तस्मिन्नटानीति मद्रक्षायै गिरिसीम्निकोमलपदन्यासः पुरभ्यासितः नो चेदिव्यगृहान्तरेषु सुमन स्थल्पेषु वेद्यादिषु प्रायत्सु शिलातलेषु नटनं शम्भो किमर्थं तव कञ्चित्कालमुमामहेश भवतः पादारविन्दार्चनैः कञ्चिद्ध्यानसमाधिभिश्च नतिभिः कञ्चित् कथाकर्णनैः कञ्चिदवेक्षणैश्च नुतिभिः कञ्चिद्दशामीदृशी यः प्राप्नोति मुदा त्वदर्पितमना जीवन् समुग्धं खलु बाणत्वं वृषभत्वमर्धवपुषा भार्यात्वमार्यापते घोणित्वं सखिता मृदङ्गवहता चेत्यादिरूपं दधौ
त्वत्पादे नयनार्पणं च कृतवान् त्वद्देहभागो हरिः पूज्यतरः स एव हि न चेत् को वा तद्धन्योऽधिकः जननमृत्युयुतानां सेवया देवतानां न भवति सुखलेशा संश्रयो नास्ति तत्र अजनिममृतरूपं साम्बमीशं भजन्ते ये इह परमसौख्यं ते हि धन्या लभन्ते शिव तव परिचर्या सन्निधानाय गौर्या भव मम गुणधुर्यां बुद्धिकन्यां प्रदास्ये सकलभुवनबन्धो सच्चिदानन्दसिन्धो सदय हृदय गेहे सर्वदा संवसत्वम् जलधिमथनदक्षो नैव पातालभेदी न च वनमृगयायां नैव लुब्धप्रवीणः असन्नकुसुमभूषा वस्त्रमुख्यां सपर्यां कथय कथमहन्ते कल्पयानीन्दुमौळे पूजाद्रव्यसमृद्धयो विरचिता पूजां कथं कुर्महे पक्षित्वं न च वा किटित्वमपि न प्राप्तं मया दुर्लभम् जाने मस्तकमङ्घ्रिपल्लवमुमा जाने न तेऽहं विभो न ज्ञातं हि पितामहेन हरिणा तत्त्वेन तद्रूपिणा असनं गरणं फणीकलापो वसनं चर्म च वाहनं महोक्षः मम दास्यसि किमस्ति शम्भो तव पादाम्बुज भक्तिमेव देहि यदा कृताम्भोनिधिस्येतु बन्धनः करस्थलाधकृतपर्वताधिपः भवानि ते लङ्घितपद्मसम्भवस्तदा शिवार्च स्तव भावनक्षमः नतिभिर्नुतिभिः स्वमीशपूजा विधिभिर्ध्यानसमाधिभिर्न तुष्टः धनुषामुसलेन चास्मभिर्वा वदते प्रीतिकरं तथा करोमि वचसा चरितं वदामि शम्भोर् अहमुद्योगविधासु ते प्रसक्तः मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदा शिवं नमामि। आद्या विद्या हृद्गता निर्गतासीत् विद्या हृद्गता त्वत्प्रसादात् सेवे नित्यं श्रीकरं त्वत्पदाब्जं भावेर्मुक्तेर्भाजनं राजमौळे दूरीकृतानि दुरितानि दुरक्षराणि दौर्भाग्यदुःख दुरहङ्कृतिनि दुर्वचांसि सारं त्वदीयचरितं नितरां पिबन्तं गौरी समामिह समुद्धरः सत्कटाक्षैः सोमकलाधरमौळौ कोमलघनकन्धरे महामहसि स्वामिनि गिरिजानाथे मामकहृदयं निरन्तरं रमतां सारसनाते नयने तावेव करौ स एव कृतकृत्यः यायेयौ यो भर्गं वदति क्षेते सदार्चत स्मरति अतिमृदुलौ मम चरणाम् अतिकठिनं ते मनो भवानी सा इति विचिकित्सां सन्त्यजा शिव कथमासीद् गिरौ
तथा प्रवेशः धैर्याङ्कुशेन निभृतं रभसादाकृष्य भक्तिशृङ्खलया पुरहरचरणालाने हृदयमदेभं वधानचिद्यन्त्रैः प्रचरत्यभितप्रगल्भवृत्त्या मदवानेशा मनः करीगरीयान् परिगृह्य नयेन भक्तिरज्वा परमस्ताणुपदं दृढं नयामुम् सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषाविशेषाम् उपगतविनयां द्योतमानार्थरेखां कल्याणीं देवगौरी प्रिया मम कविता कन्यकां त्वं गृहाण इदं ते युक्तं वा परमशिवकारुण्यजलधे गतौ तिर्यग्रूपं तव पदशिरोदर्शनधिया हरिब्रह्माणौ तौ दिवि भुवि चरन्तौ श्रमयुतौ कथं शम्भो स्वामिन् कथय मम वेद्योऽसि पुरतः स्तोत्रेणालमहं प्रविस्मिनवृषा देवा विरिञ्चादयः स्तुत्यानां गणनां प्रसङ्गसमये त्वामग्रगण्यं विदुः माहात्म्याग्रविचारणप्रकरणे दानातुशस्तोमवत् धूतास्त्वां विदुरुत्तमोत्तमफलं शम्भो भवत्सेवका करचरणकृतं वा कर्मजं कायजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतत् क्षमस्व शिव शिव करुणाब्धे श्रीमहादेव शम्भो जय जय करुणाब्धे श्रीमहादेव शम्भो। शिवानन्दलहरी समाप्तम्।